तस्य नवविधस्थलप्रसङ्गः। माहेश्वरस्थलम्। अगस्त्य उवाच भक्तस्थलं समाख्यातं भवता गणनायका केन वा धर्मभेदेन भक्तो माहेश्वरो भवेत्। श्रीरेणुक उवाच केवले सहजे दाने निष्णात शिव तत्परः ब्रह्मादिस्थान विमुखो भक्तो माहेश्वर स्मृतः। भक्तेर्व्यदा समुत्कर्षो भवेद्वैराग्य गौरवात् तवा माहेश्वर प्रोक्तो भक्तस्थिरविवेकवान्। माहेश्वर स्थलं वक्ते यथोक्तं शम्भुना पुरा माहेश्वर प्रशंसादौ लिङ्गनिष्ठा ततः परम्। पूर्वाश्रय निरासच्च तथा द्वैत निराकृतिः औहानवर्जनं पश्चात् अष्टमूर्ते निराकृतिः। सर्वगत्वा निरासस्य शिवत्वं शिवभक्तयो एवं नवविधं प्रोक्तं माहेश्वर महास्थलम्। अदितक्रमशो वक्ते स्थलभेदस्य लक्ष्मणं समाहितेन मनसा श्रूयतां भवता मुने। अथ माहे इति माहेश्वर नवविध माहेश्वरस्थलम्। अथ माहेश्वर प्रशंसास्थलम्। विश्वस्मादधिको रुद्रो विश्वानुग्रहकारकः इति यस्य स्थिरा बुद्धिः स वै माहेश्वर स्मृतः। ब्रह्मादैर्मलिनप्रायैः निर्मले परमेश्वरे साम्योक्तिं यो न सहते स वै माहेश्वराभिधः। ईश्वर सर्वभूतानां ब्रह्मादीनां महानिति बुद्धियोगात् तदासक्तो भक्तो माहेश्वर स्मृतः। ब्रह्मादिदेवताजालं मोहितं मायया सदा अशक्तं मुक्तिदाने तु क्षयातिशय संयुतम्। अनादिमुक्तो भगवान् एक एव महेश्वरः मुक्तिदश्चेति यो वेद स वै माहेश्वर स्मृतः। क्षयातिशया संयुक्ता ब्रह्म विष्णादि संपदः तृणवन्मन्यते युक्त्या वीरमाहेश्वर सदा। शब्दस्पर्शादि संपन्ने सुखलेशे तु निःस्पृहा शिवानन्दे समुत्कण्ठो वीरमाहेश्वरो भवेत्। परस्त्री संगनिर्मुक्तः परद्रव्य पराग्मुखः शिवार्थकार्य संपन्नः शिवागमापरायणः। स्तुतिरसास्वाद मोदमानमुना शुचिः
शिवोत्कर्ष प्रमाणानां सम्पादन समुद्यतः निर्ममो निरहङ्कारो निरस्तक्लेशपञ्जरः अस्पृष्टमदसम्बन्धो मात्सर्यावेशवर्जितः निरस्तमनोन्मेषो निर्धूतत्रोध विप्लवः सदा सन्तुष्टहृदयः सर्वप्राणिहिते रतः निवारणसमुद्योगी शिवकार्यविरोधिनां सहचारी सदा कालं शिवोत्कर्षाभिधायभिः शिवापकर्ष प्राप्तौ प्राणत्यागेभ्य शङ्कितः शिवैकनिष्ठा सर्वात्मा वीरमाहेश्वरो भवेत् इति माहेश्वरस्थलम् अथ लिङ्गनिष्ठास्थलम् अस्य माहेश्वरशोक्तम् लिङ्गनिष्ठा महास्थलम् प्राणात्मयेऽपि सम्पन्ने यदा त्याज्यं विधीयते अपगच्छतु सर्वस्वं शिवस्येदनमस्तु वा माहेश्वरो न मुञ्चेत् लिङ्गपूजा महाव्रतम् लिङ्गपूजामकृत्वा तु येन भजन्ति मानवाः तेषां महात्मानां हस्ते मोक्षलक्ष्मीरुपस्थिता किमन्वैर्धर्मकलिलैः कीकशार्थप्रदायभिः साक्षान्योक्षप्रदशम्भोः धर्मो लिङ्गार्चनात्मकः अर्पितेनान्नपानेन लिङ्गे नियमपूजिते ये देहवृत्तिं कुर्वन्ति महामाहेश्वराहिते चिन्मये शाङ्करे लिङ्गे स्थिरं येषां मनः सदा विमुक्तेतर सर्वार्थं ते शिवा नात्र संशयः लिङ्गे यस्य मनोलीनं लिङ्गस्तुतिपरा च वाक् लिङ्गार्चन परौ हस्तौ स रुद्रो नात्र संशयः लिङ्गनिश्यस्य किं तस्य कर्मणा स्वर्गहेतुना नित्यानन्द शिवाप्राप्तिः यस्य शास्त्रेषु निश्चिता लिङ्गनिष्ठा परं शान्तं भूतिरुद्राक्षसंयुतं प्रशंसन्ति सदा कालं ब्रह्माद्या देवता मुदा इति लिङ्गनिष्ठास्थलम् अतः पूर्वाश्रमनिरसनस्थलम् लिङ्गैक्यनिष्ठहृदयः सदा माहेश्वरो जनः पूर्वाश्रयगतान् धर्मान् त्यजेत् स्वाचाररोधकान् स्वजातिकुलजान् धर्मान् लिङ्गनिष्ठा विरोधिनः त्यजन्माहेश्वरो ज्ञेयः पूर्वाश्रयनिरासकः शिवसंस्कारयोगेन
विशुद्धानां महात्मनां किं पूर्वकालिकैर्धर्मैः प्राकृतानां हिते मताः शिवसंस्कारयोगेन शिवधर्मानुषङ्गिणां प्राकृतानां न धर्मेषु प्रवृत्तिरुपपद्यते विशुद्धा प्राकृताश्चेते द्विविधा मनुषा स्मृताः शिवसंस्कारिणा शुद्धाः प्राकृता इतरे मताः वर्णाश्रमादिधर्माणां व्यवस्था हि द्विधा मता एका शिवेन निर्दिष्टा ब्रह्मणा कथिता परा शिवोक्तधर्मनिष्ठा तु शिवाश्रमनिषेविणां शिवसंस्कारहीनानां धर्मपैतामहाः स्मृताः शिवसंस्कारयुक्तेषु जातिभेदो न विद्यते काशेषु वै निदग्धेषु यथा रूपं न विद्यते तस्मात् सर्वप्रयत्नेन शिवसंस्कारसंयुतः जातिभेदं न कुर्वेत् शिवभक्ते कदाचन इति पूर्वाश्रमनिरसनस्थलम् अथ सर्वाद्वैतनिरसनस्थलम् पूज्य पूजकयोर्लिङ्ग जीवयोर्भेदवर्जने पूजा कर्माद्य सम्पत्तेः लिङ्गनिष्ठा विरोधतः सर्वाद्वैतविचारस्य ज्ञानाभावे व्यवस्थितेः भवेन्माहेश्वरकर्मी सर्वाद्वैतनिरासकः प्रेरकं शङ्करं बुद्ध्वा प्रेर्यमात्मानमेव च भेदात्तं पूजये नित्यं न चाद्वैतपरो भवेत् पतिः साक्षान्महादेवः पशुरेश तदाश्रयः अनयो स्वामिभृत्यत्वम् अभेदे कथमिष्यते साक्षात्कृतं परं तत्त्वं यदा भवति बोधतः तदा द्वैतसमापत्तिः ज्ञानहीनस्य न क्वचित् भेदस्य कर्म हेतुत्वाद् व्यवहार प्रवर्तते लिङ्गपूजादिकर्मस्थो न चाद्वैतं समाचरेत् पूजादिव्यवहारस्यात् वेदाश्रयतया सदा लिङ्गपूजा परस्तस्मात् नाद्वैतो निरतो भवेत् इति सर्वाद्वैतनिरसनस्थलम् अथ औहाननिरसनस्थलम् लिङ्गार्चन परशुद्धः सर्वाद्वैतनिरासकः श्रेष्ठलिङ्गे शिवाकारे न तमावाहयेत् शिवम् यदा शिवकलायुक्तं लिङ्गं दद्यान् महागुरुः तदारभ्य शिवस्तत्र शिष्यत्याह्वानमत्र किम् संस्कारेषु लिङ्गेषु
सदा सन्निहित शिवः तत्राह्वानं न कर्तव्यं प्रतिपत्तिविरोधकम् नाह्वानं न विसर्गं च श्रेष्ठलिङ्गे तु कारयेत् लिङ्गनिष्ठा परो नित्यम् इति शास्त्रस्य निश्चयः इति आह्वाननिरसनस्थलम् अथ अष्टमूर्तिनिरसनस्थलम् यथात्मशिवयोरैक्यम् नाम तं कर्म संगिनः तथा शिवात् पृथिव्यादेः अद्वैतमपि नेष्यते पृथिव्यादष्टमूर्तित्वम् ईश्वरस्य प्रकीर्तितम् तरदिष्टातृभावेन न साक्षादेकभावतः कृत्वादिकमिवं सर्वं कार्यं कर्ता महेश्वरः नैतत् साक्षान् हेशोऽयं कुलालो मृत्तिका यथा पृथिव्यादात्मा पर्यन्त प्रपञ्चो ह्यष्टधा स्थितः तनुरीशस्य चात्मायं सर्वतत्त्वनियामकः शरीरभूतादेतस्मात् प्रपञ्चात् परमेष्टिनः आत्मभूतस्य देवस्य नाभेदो न पृथक् स्थितिः अचेतनत्वात् पृथ्व्यादेः अज्ञत्वाद् आत्मनस्तथा सर्वज्ञस्य महेशस्य नैकरूपत्वमिष्यते इति यश्चिन्तयेन्नित्यं पृथ्वादेरष्टमूर्तितः विलक्षणं महादेवं सोऽष्टमूर्ते निरासकः इति अष्टमूर्तिनिरसनस्थलम् अथ सर्वगत्वनिरसनस्थलम् सर्वगत्वे महेशस्य सर्वत्राराधनं भवेत् न लिङ्गमात्रे तन्निष्ठो न शिवं सर्वगं स्मरेत् सर्वगोपी स्थितशम्भुः स्वाधारे हि विशेषतः तस्मान्यत्र विमुखः श्रेष्ठलिङ्गे यजेच्छिवम् शिवः गतश्चापि स्वाधारे व्यज्यते वृषम् शमीगर्भे यथा वह्निः विशेषेण विभाव्यते सर्वगत्वं महेशस्य सर्वशास्त्रविनिश्चितं तथाप्याश्रया लिङ्गादौ पूजार्थमधिका स्थितिः नित्यं भाषे तदीयस्त्वं या ते रुद्रशिवा तनोः अघोरा पापकाशीते श्रुतिराह सनातनी तस्मात् सर्वप्रयत्नेन सर्वस्थानपराङ्मुखः श्रेष्ठलिङ्गे महादेवं पूजयेत् पूजकोत्तमः शिवस्य सर्वगत्वेऽपि सर्वत्र रतिवर्जितः श्रेष्ठलिङ्गे यजन् देवं सर्वगत्वनिरासकः
इति सर्वगत्वनिरशनस्थलम् अथ शिवजगन्मयास्थलम् पूजाविधौ नियम्यत्वात् लिङ्गमात्रे स्थितं शिवम् पूजयन्नपि देवस्य सर्वगत्वं विभावयेत् यस्यादेतत् समुत्पन्नं महादेवाच्चराचिरं तस्मादेतन्विद्धेत् यथा कुम्भादिकं मृदः शिवतत्त्वात् समुत्पन्नं जगदस्मान् विद्यते वेणोर्मिबुद्बुदाकारं यथा सिन्धोर्न विद्यते यथा तन्तुभिरुत्पन्नः पटस्तन्तुमया स्फुटः तथा शिवात् समुत्पन्नं शिव एव चराचरम् आत्मशक्तिविवकाशेन शिवो विस्मात्मना स्थितः कुटीभावाद्यथा भाति पटस्वस्य प्रसारणात् तस्मात् शिवमयं सर्वं जगदेतच्चराचरम् तदभिन्नतया भाति सर्वत्वमिवारज्जुतः रज्जौ सर्वत्ववद्भाति शुक्तौ च रजतत्ववत् चोरत्ववदपि स्थानौ मरीच्यां च जलत्ववत् गन्धर्वपुरवज्ञोम्नि सच्चिदानन्दलक्षणे निरस्तभेदद्भावे शिवे विश्वं विराजते पत्रशाखादिरूपेण यथा तिष्ठति पादपः तथा भूम्यादिरूपेण शिव एको विराजते इति शिवजगन्मयस्थलम् अथ भक्तदेहि लिङ्गस्थलम् समस्तजगदात्मापि शङ्कर परमेश्वरः भक्तानां हृदयाम्भोजे विशेषेण विराजते कैलासे मन्दरे चैव हिमाद्रौ कनकाचले हृदयेषु च भक्तानां विशेषेण व्यवस्थितः सर्वात्मापि परिच्छिन्नो यथा देहेषु वर्तते तथा स्वकीयभक्तेषु शङ्करो भासते सदा नित्यं भाति त्वदीयेषु या ते रुद्रशिवातनोः अघोरा पापकाशीति श्रुतिराह सनातने विशुद्धेषु विरक्तेषु विवेकिषु महात्मसु शिवतिष्ठति सर्वात्मा शिवलाञ्छनधारिषु नित्यं सन्तोषयुक्तानां ज्ञाननिर्धूतकर्मणां माहेश्वराणामन्तस्तो विभाति परमेश्वरः अन्यत्र शम्भोरतिमात्रशून्यो निजेष्टलिङ्गे नियतान्तरात्मा शिवात्मकं विश्वमिदं विबुध्यन् माहेश्वरोऽसौ भवति प्रसादी
इति भक्तदेहिकलिङ्गस्थलं समाप्ते। ॐ तत्सत् इति श्रीशिवगीतेषु सिद्धान्तगमेषु शिवाद्वैतविद्यायां शिवयोगशास्त्रे श्रीरेणुकाग्रस्तसंवादे वीरशैवधर्मनिर्णये श्रीशिवयोगि शिवाचार्य विरचिते श्रीसिद्धान्तशिखामणौ माहेश्वरस्थले माहेश्वर प्रशंसादिन विधस्थल प्रसंगो नाम 10 परिच्छेदः। ಚೆನ್ನಾಗ್ ಬಂತ್ರಿ, ಚೆನ್ನಾಗ್ ಬಂತು. ಹಾ ಹೇಳ್ತೀನಿ.